श्री हनुमान आंजनेय अष्टोत्तरशतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वासन्नबद्धः लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्रहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बलार्कसदृशाननः विभीषणः प्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसञ्जीवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजयेन्द्रियः रामसुग्रीवसङ्घात महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तशान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रतिहर्तामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरवेदकः दशबाहुर्लोर्कपूज्यो जामवन्तप्रतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः आञ्जनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वासन्नबद्धः लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्रहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः
अञ्जनागर्भसम्भूतो बलार्कसदृशाननः विभीषणः प्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसञ्चिवो धीरः शूरो दैत्यकुलान्तकः सुरार्जितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजयेन्द्रियः रामसुग्रीवसङ्घात महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तशान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः शीतान्वेषणपण्डितः वज्रदृष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः इन्द्रजित्प्रतिहर्तामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरवेदकः दशबाहुर्लोर्कपूज्यो जामवन्तप्रतिवर्धनः सीतासमेतश्रीराम पादसेवाधुरन्धरः इत्येव श्रीहनुमतो नाम्नाष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वकामान् वाप्नुयात्।